भूतान् पान्तु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चुबुकं पातु शङ्करः पार्श्वे पातु पतङ्गच्च पृष्ठं पातु प्रभाकरः कुक्षिं दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शुमालिनाभिं मे कटिं पात्वमराग्रणे पुरु पातु ग्रहपतिः जानुनि पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्डः पातु पादो मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयत्सुधिः सदीर्घायुः सदा भोगे स्थिरसम्पद्विजायते धर्मसञ्चारिणे लोके तये श्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टुं मशक्ता भयविह्वला मित्रो यन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्तिव दह्यते